विश्वम् दर्पणदृश्यमाननगरे तुल्यम् निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतम् यथा निद्रया यत्साक्षात् कुनुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदम् प्राङ्निर्विकल्पम् पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावेव विजृम्भयत्यपि महा योगेव यस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये यस्यैव स्फुरणम् सदात्मकम् असत्कल्पार्थकम् भासते साक्षात्तत्त्वमवीति वेदवचसा यो बोधयत्याश्रिता यत्साक्षात्करणात् भवेद् न पुनरावृत्तिर्भवाम्बोनिधौ तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहा दीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमैव